त्रयोविंशोऽध्यायः। सुदर्शन का शशिकला के साथ भारद्वाज आश्रम के लिए प्रस्थान, युधाजित तथा अन्य राजाओं से सुदर्शन का घोर संग्राम, भगवती सिंहवाहिनी दुर्गा का प्राकट्य, भगवती द्वारा युधाजित और शत्रुजित का वध, सुबाहु द्वारा भगवती की स्तुति। व्यास उवाच तस्मै गौरव भोज्यानि विधाय विधित्तदा वासराणि च षड्राजा भोजयामास भक्तितः। एवमेवा कार्याणि कृत्वा सर्वाणि पार्थिवः परिवरहं प्रदत्त्वात् मन्त्रयन् सचिवैः सह दूतैः कथितं श्रुत्वा मार्गसंरोधनं कृतं। बभूव भीमना राजा सुबाहुः अमितद्युतिः। सुदर्शनः तदुवाच श्वशुरं संसितव्रतम् अस्मान् विसर्जयास्तु त्वं गमिष्यामो ह्यशङ्किताः। भरद्वाजाश्रमं पुण्यं गत्वा तत्र समाहितः निवासाय विचारो वै कर्तव्यं सर्वथा नृपः। नृपेभ्यश्च न कर्तव्यः भयं किञ्चित् त्वया नघा। जगन्माता भवानी मे माहात्म्ये वै करिष्यते। व्यास उवाच तस्य इति मतं ज्ञाय जामातुः नृपः सत्तमं विसर्जनं धनं दत्त्वा प्रतस्थे सोऽपि सत्वरः। बलेन महतविष्टो वनो नृपोत्तमं सुदर्शनो वृतः तत्र च चालं पतिनिर्भयः। रथे परिवृत्तः शदारो रथसंस्थितः गक्षन् तदर्श सैन्यानि नृपाणां रघुनन्दनं। सुबाहुरपि तान् वीक्ष्य चिन्ताविष्टो बभूव। विधिवत्स शिवां चित्ते जगां शरणं मुदा। जजापैः काक्षरं मन्त्रं कामराजम् अनुत्तमं। निर्भयो भीतशोकस्य पत्न्या स नवोढ्यया। ततः सर्वे महीपाला कृत्वा कोलाहलं तदा। उत्थितां सैन्यं संयुक्ता हन्तुं कामास्तु कन्यकाम्। काशीराजस्तु तान् दृष्ट्वा हन्तुं कामो बभूव निवारितः। तदात्यर्थ राघवेण जिगीषता। तत्रापि नेतुं शङ्काश्च भैर्यश्च न कन्दुन्दुभेः। सुबाहोश्च नृपाणाञ्च परस्पराजिघांसतान्। शत्रुजितसंवृत्तः स्थितः तत्र जिघांसया। युधाजित सायार्थं सनद्धं बभूव सः। केचित् प्रेक्षकास्तस्य सहानिकैः स्थिताः तदा। युधाजित आकृतो गत्वा सुदर्शनम् उपस्थितः। शत्रुजितेन सहितो हन्तुं भ्रातरमानुजः। परस्परं ते बाणैः अधैस्तक्षोः क्रोधमूर्छिता। मम्मर्दः सुमास्तत्र सम्प्रदनं सुमार्गणैः। काशीपतिः प्रादुर्बभूव सहसा देवी सिंहोपरि स्थिता। नानायुधधरा रम्या वराभूषणभूषिता। दिव्याम्बरपरिधानं गन्धारवस्त्रसंयुक्तं। तं दृष्ट्वा ते अथ भूपालं विस्मयं परमं गता। केयं सिंहसमारूढा कुतो वेति सम उपस्थिता। सुदर्शनस्तु तां वीक्ष्य सुबाहुम् इति च अब्रवीत्। पश्य राजन् महादेवीम् आगता दिव्यदर्शनम् अनुग्रहाय मे नूनं प्रादुर्भूता दयान्वितः। निर्भयोऽहं महाराजः जातोऽस्मि निर्भयादपि। सुदर्शनं सुबाहुश्च ताम् आलोक्य पराननम् प्रणाम चक्रतुस्तस्या मुदितो दर्शनेन च गणाद च तथा सिंहो गजास्त्रस्तास्य कंपिरे
बभुर्वाता महाघोरा दिशश्चान् सुदारुणा सुदर्शनस्तदा प्राह निजं सेनापतिं प्रदेः मार्गे व्रजं त्वं तरसा भूपाला यत्र संस्थिता किं करिष्यन्ति राजनः कुपिता दुष्टचेतसा शरणार्थं च सम्प्राप्ता देवी भगवती न निरातङ्कैश्च गन्तव्यं मार्गे अस्मिन् भूशङ्कुले स्मृता मया महादेवी रक्षणार्थमुपागता तत् श्रुत्वा वचनं सेनापतिस्तेन पथाव्रजत युधाजित संक्रुद्ध तानुवाजमयी पतिं किं स्थिता भयत्रस्ता निघ्नतुः कन्यकान्युतम् अवमन्यं च न सर्वान् बलहीनो बलाधिकान् कन्यां गृहीत्वा संजति निर्भयस्तरसाशिशो किं भीता कामिनी वीक्ष सिंहोपरि सुसंस्थितान् नोपेक्षो हि महाभाग हन्तव्यो अत्र समाहिते हन्त्यैव संगृहीष्यामि कन्याचार विभूषणां नायं केसरीणां दत्तां छेतुम् अर्हसि चम्बुकः इति उक्त्वा संयुक्तं शत्रुजितसहितः तदा जोधुं कामं सुसंप्राप्तो युधाजितक्रोध संवृतः मुमोचं विशिखास्तूर्णं समपुङ्खाच्छिलाशितान् धनुराकृष्य कर्णान् कर्मार परिवारितः हन्तुं कामं सुदुर्मेधा दुर्दर्शनमथ उपरि सुदर्शनमस्तु तान्वारिणी शिच्छिदापतत् क्षणात् एवं युद्धे प्रवृत्ते अथ चूकोपचण्डिका वृषं दुर्गादेवी मुमोच अथ बाणानिधाजितं प्रदेः नानारूप तदा जाता नाना सतधरा शिवा सम्प्राप्ता तुमुलं तत्र चकारं जगदम्बिका शत्रुजिन् निहन्त तत्र जुधाजितपि पार्थिवः पतितौ तौ रथाभ्यां तु जयशब्दस्तदा भवत विस्मयं परमं प्राप्ता भूपा सर्वे विलोक्यतां निधनं मातुलस्यापि भागिन्येयस्य संयुगे सुबाहु अपि तद् दृष्ट्वा निधनं संयुगे तयोः तुष्टाव परं प्रीतो दुर्गा दुर्गति नाशिनीं सुबाहुवाच नमो दिव्यै जगद्धात्रै शिवायै सततं नमः दुर्गायै भगवत्यै ते कामदायै नमो नमः नमः शिवाय शान्त्यै ते विद्यायै मोक्षदे नमः विश्वव्याप्त्यै जगन्मातर्जगद्धात्रै नमो नमः शिवे नाहं गति तव धिया परिचित्यन्य वै जनामि देवी सगुणं किल निर्गुणायाः किं स्तोमि विश्वजननीं प्रकटप्रभवा भक्तार्तिनाशन परा परमा च शक्तिं वाग्देवता त्वमसि सर्वगतैव बुद्धिर्विद्या मतिर्गतिर्ष्यपि सर्वजन्तु त्वां स्तोमि किं त्वमसि सर्वमनोनियन्त्रे किं स्तूयते हि सततं खलु च आत्मरूपं ब्रह्मा हरस्य हरि अपिनिशं स्तुवन्तो नान्तं गता सुरवरा किल ते गुणानां क्वाहं विभेदम् अति अम्बगुणैर्वृता वै वक्तुं क्षमस्व तव चरित्रम् अहो प्रसिद्धः सत्सङ्गतिः कथं न करोति कामं प्रासङ्गिकापि विहिता खलु चित्तशुद्धेः या मातुः अस्मभिः तेन समागमेन प्राप्तं मया अद्भुतमिदं तव दर्शनं वै ब्रह्मापि वाञ्छति सदैव हरो हरिश्च सेन्द्रासुरास मुनयोः विदितार्थतत्त्वा यद्दर्शनं जननी ते अद्य मया दुरापम् वाहं सुमन्दमतिराशो
तवावलोकम् क्वेदं ममानि भवभेषजं द्वितीयं ज्ञातासि देवी सततं किल भावयुक्ता भक्तानुकंपा परामरवर्गपूज्या किं वर्णयामि तव देवि चरित्रम् एतद् यद् रक्षितो अस्ति विस्मे अत्र सुदर्शनोऽयं शत्रुहतौ शुबलिनौ तरसा त्वयाध्यय भक्तानुकंपी चरितं परमं पवित्रं नाश्चर्यम् एतद् इति देवी विचारितो अर्थे त्वं पासि सर्वम् अखिलम् इष्टजङ्गमं वै रातस्त्वया च विनिहित्य रिपुदयातः संरक्षितो अयमधुना ध्रुवसन्धिमनोः भक्तस्य सेव परस्य स्वयशो अप्तिदीप्तं कर्तुं भवानि रचितं चरितं त्वयि एततः न उचेत कथं सुपरिगृह्य सुतां मदीयां युद्धे भवेत् कुशल वाननववद्यशीलः शक्ताशी जन्म मरणाद् भयान् विहन्तु किं चित्रस्य किल भक्तजनस्य कामं त्वं गीयसे जननी भक्तजनैर्पारा तुम पाप पुण्य रहिता सगुणा गुणा च तुम दर्शनाद अहो सुकृतिं कृतार्थो जातो वस्मि देवी भुवनेश्वरी धन्य जन्म बीजं न ते न भदनं किल वेद्मि मातः ज्ञातस्त्व वाद्यमहिमां प्रकट प्रभावा व्यास उवाच एवं स्तुता तदा देवी प्रसन्नवदना शिवा उवाच तं नृपदेवी परं वरसुव्रतः श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रस्यां संहितायां तृतीयस्कन्धे सुबाहुकृत देवी स्तुतिवर्णन नाम त्रयोविंशोऽध्यायः अथ चतुर्विंशोऽध्यायः सुबाहु द्वारा भगवती दुर्गा से सदा काशी में रहने का वरदान मांगना तथा देवी का वरदान देना, सुदर्शन द्वारा देवी की स्तुति तथा देवी का उसे अयोध्या जाकर राज्य करने का आदेश देना, राजाओं का सुदर्शन से अनुमति लेकर अपने अपने राज्य को प्रस्थान करना। व्यास उवाच तस्माद् वचनं श्रुत्वा भवान्यां च नृपोत्तमम् प्रोवाचं वचनं तत्र सुबाहु भक्ति संयुक्तं सुबाहुवाच राज्यं भूमण्डलस्य च एकतो दर्शनं ते वै न च तुल्यं कदाचन दर्शनात् सदृशं किंचित् दृश्यलोकेषु नास्ति ते कं वरं देहि चाहे याचे अहं कृतार्थो अस्मि धरातले एतद् इच्छामि अहं मातर याचितं वाञ्छितं वरं तव भक्ति सदा मे अस्तु निश्चलां येन पायिनी नगरे अत्र त्वया मातः स्थातव्यः मम सर्वदा दुर्गा देवी इति नाम्ना वै त्वं शक्तिः संस्थिता रक्षा त्वया च कर्तव्या सर्वथा नगरस्य च यथा सुदर्शन त्रातोर्पुषङ्घादनामयः तत्र तथा अत्र रक्षां कर्तव्या वाराणस्यां त्वयाम्बिके यावत् पुरीं भवेत् भूमौ सुप्रतिष्ठा सुसंस्थिता तावत् त्वया अत्र स्थातव्यः दुर्गे देवी कृपानिधे वरोऽहं मम ते देव देयः किम् अन्य प्रार्थयामि अहं विविधान् सकलान् कामान् देहि मे विद्विषोजयेः अभद्राणां विनाशश्च कुरु लोकस्य सर्वदा। व्यास उवाच सम्प्रार्थितं देवी दुर्गा दुर्गतिनाशिनीं तम् उवाच नृपं तत्र स्तुत्वा वै संस्थितं पुरः दुर्गोवाच राजन् सदा निवासो ते मुक्तियुर्या भविष्यति रक्षार्थं सर्वलोकानां यावत् तिष्ठति मेदिनीम्। सुदर्शनः तत्र समागम्य मुदान्वितः प्रणम्य परया भक्त्या तुष्टाव जगदम्बिकाम् अहो कृपा
ते कथयामि अहं किं त्रातस्त्वया यत्किलं भक्तिहीनः भक्तानुकम्पी शकलो जननो अस्ति विमुक्त भक्ते वनम्रतते त्वं देवी सर्वसुजते प्रपञ्चम् सुतं मया पालयसे स्वसृष्टं त्वमसि संहारपरे च काले न ते अत्र चित्रं मम रक्षणं वै करोमि किमिवे वद अद्येवि कार्यं को वा व्रजामि इति अनुमोदयासो कार्यं विमूढो अस्मि तव आज्ञाहं गच्छामि तिष्ठे विहरामि मातः व्यास उवाच तं तया भाषमाणं तु देवी प्रादयान्विता गक्षायोध्यां महाभाग कुरुराज्यं कुलोचितं स्मरणीया सदाहं ते पूजनीया प्रयत्नः संविधास्याम् अहं नित्यं राज्ये ते निपत्मः अष्टमांश चतुर्दशम्यां नवमांश विशेषतः मम पूजां प्रकर्तव्या बलिदान विधानतः अर्चा मदीया नगरे स्थापनीया त्वया नघः पूजनीया प्रयत्नेन त्रिकालं भक्तिपूर्वकं शरत्काले महापूजा कर्तव्या मम सर्वदा नवरात्र विधानेन भक्तिभावयुतेन च चैत्रे अश्विनी तथा आषाढ़े माघे कार्यो महोत्सवः नवरात्रि महाराज पूजा कार्या विशेषतः कृष्णपक्षे चतुर्दश्यां मम भक्ति समन्वितः कर्तव्या निशार्दूल तथाष्टम्यां सदा बुधये सूत उवाच दिजुक्त्वा अन्तर्हिता देवी दुर्गा दुर्गतिनाशिनीं नता सुदर्शनेन स्तुता बहुविस्तरम् अन्तर्नीता तु तां दृष्ट्वा राजानं सर्वैकते प्रणेमस्तु समागम्य यथा शक्रं सुरास्तथा सुबाहुरपि तं नत्वा स्थित्याग्रे मुदानुतः ऊचु सर्वे महीपाला अयोध्याधिपतिं तदा त्वम् अस्माकं प्रभु शास्ता अशोकास्ते वयं तदा कुरु राज्य अयोध्यायां पाल्यान् स्मारन् नृपोत्तमम् तत्प्रसादन् महाराज दृष्ट्वा विश्वेश्वरी शिवा आदिशक्ति भवानी सा चतुर्वर्ग फलप्रदा धन्यः त्वं कृतोऽसि बहुपुण्यो धरातले तस्मात् यच्च तत्कृते देवी प्रादुर्भूता सनातने न जानीमो वयं सर्वे प्रभावं नृपसत्तमं चण्डिकायास्तमो युक्ता मायजा मोहिता सदा धनदारसुता नाम च चिंतने अविरता सदा मग्ना महार्णवे घोरे काम क्रोध रसाकुले पृच्छाम स्वाम महाभाग सर्वज्ञो असि महामते केयं शक्तिं कुतो जाता किं भावावदस्वयत भवत्वं नौश्च संसारे साधवो अति दयापरः तस्मात् नो वद काकुतस्थ देवी महात्म्य उत्तमम् यत्प्रभावा च सा देवी यत् स्वरूपा उद्भवा तत्सर्वं स्वत्मीक्षामि स्त्वं ब्रूहिणीवरोत्तमः व्यास उवाच इति पृष्ठ तदा तैस्तो ध्रुवं सन्धि श्रुतो नृपः विचिन्तमन् सा देवी तानुवाच मुदान्वितः सुदर्शन उवाच क्रमब्रवीम महीपालः तस्याचरितोत्तमं ब्रह्मादेव न जानन्ति शेषासुरगणास्तथा सर्वस्याद्या महालक्ष्मी वरेण्यां शक्तिरुत्तमा सात्विकी यं महीपालं जगत्पालं तत्परा सृजेत या रजोरूपा सत्वरूपा च पालने संहारे च तमोरूपा त्रिगुणा सा सदा मता निर्गुणा परमा शक्ति सर्वकाम फलप्रदा सर्वेषां कारणं सा किं ब्रह्मादीनां नृपोत्तमं निर्गुणा सर्वथा ज्ञातुं शक्त्या योगिभिर्नृपाः सगुणा सुखसेव्या सा चिन्तनीया सदा बुधये राजन् उवाच बालम एवं वनं प्राप्तस्त्वं तु नूनं वयातुरं कथं ज्ञाता त्वया देवी
परमा शक्ति उत्तमां भाषिता कथं चैव पूजिता च कथं नृपः या प्रसन्ना तु सहायं चकारं त्वरयान्वितः। सुदर्शन उवाच बालभवान् मया प्राप्तः बीजं तस्यासु सम्मतः स्मराशि प्रजापति नित्यं कामबीजादि निपं नृपाः ऋषभि कथ्यतां सा मया ज्ञाताम्बिका शिवा स्मरामि तां दिवरात्रं भक्त्या परमया परां। व्यास उवाच तन्निशम्य वचनस्तस्य राजानो भक्ति तत्पराः तां मत्वा परमां शक्तिं निरयुः स्वगृहान् प्रति सुबाहु गमनत्काश्यां तां पृच्छन् सुदर्शनो अपि धर्मात्मा निर्जगां सुकोशलान्। मंत्रिणस्तु नृपं श्रुत्वा हतं शत्रुजितं मृधे जितं सुदर्शनश्चैव बभूव प्रेम संयुक्ता आगच्छन्तं नृपः श्रुत्वा तं साकेत निवासिनः उदयान् अन्युपादाय प्रयुः सन्मुखे जनाः तथा प्रकृत्या सर्वे नाना उपायन पाणयः ध्रुवसन्धियुक्तं मत्वा मुदिता प्रयुः प्रजा स्त्रियोरूप संयुक्तं सोऽत प्राप्य अयोध्यां सुदर्शनं सम्मान्यं सर्वलोकाश्च यजौ राजा निवेशनं बन्दिभिः स्तूयमानश्च वन्द्यमानश्च मन्त्रभिः कन्याभिः क्रियमाणाश्च लाजयेषुमनस्तैस्तथा श्रीमद्देवी भागवती महापुराणे अष्टादशसहस्रस्यां संहितायां तृतीयस्कन्धे सुदर्शनेन देवी महिमा वर्णनां चतुर्विंशोऽध्यायः। पंचविंशोऽध्यायः सुदर्शन का शत्रुजित की माता को सांत्वना देना। सुदर्शन द्वारा अयोध्या में तथा राजा सुबाहु द्वारा काशी में देवी दुर्गा की स्थापना। व्यास उवाच गत्वा अयोध्यां नृपश्रेष्ठो गृहं राज्ञ सुहृद्वरः शत्रुजितमातरं प्राह प्रणम्य शोकसंकुलाम्। मातरन्ते मया पुत्रं संग्रामे निहितं किल न पिता ते जुधाजिश्च शपेते तरणौ तथा दुर्ज्ञातौ हतौ शङ्के न अपराधो ममात्र वै अवश्यं भावि भावेषु प्रतीकारो न विद्यते न शोको अत्र त्वया कार्यं मृतपुत्रस्य मानिनीः स्वकर्म वशागो जीवो भुङ्क्ते भोगान् सुखान्। दासोऽस्मि भो मातर् यथा मम मनोरमा तथा त्वमपि धर्मज्ञेन भेदोऽस्ति मनागपे अवश्यमेव भोतव्यं कृतं कर्मं शुभाशुभं तस्मात् शोचितव्यं ते सुखे दुखे कदाचन दुखे दुःखादिकान् पश्येत सुखे पश्यन् सुखादिकम् आत्मानं शोकहर्षाभ्यां शत्रुभ्याम् इव नार्पयेत देवाधीनम् इदं सर्वं न आत्माधीनं कदाचनं न शोकेन तदा आत्मानं शोषेण मतिमानं नरः यथा दारुमयी योषा नटादीनां प्रचेष्टते तथा स्वकर्म वसुगो देवी सर्वत्र वर्तते अहं वनगतो मातर्नाभवं दुःखमानुष चिन्तयन्तं स्वकृतं कर्मं भोक्तव्याम् इति वेद्मि च मृतो मातामहोऽत्रैव विदुराजननी मम भयातुरा गृहीत्वा मां निरेयो गहनं वनं लुष्ठितां तस्करैः मार्गहीना तदा कृता पाथेयञ्च हतं सर्वं बालपुत्रा निराश्रय माता गृहीत्वा मां प्राप्ता भारद्वाज आश्रमव्रते बीतल्लोऽयं समायातस्तथा धात्रे ही कावला मुनि पत्नीभिः दयायुक्तैः समन्ततः पोषिता फलनी वारैर्वर्यः तत्र स्थितात्रय
दुःखं न मे तदायाशित सुखं न अद्यतनागमे न वैर्यं न च धर्मस्याचरणं कार्यं पुरुषेऽहं विजानतः समतिञ्ज इन्द्रियवर्गः यथा न नरकं व्रजेत मानुष्यं दुर्लभं मातः खण्डे अस्मिन् भारते शुभे आहारादि सुखं नूनं भवेत् सर्वासु योनिषु प्राप्यं तं मानुषं देहं कर्तव्यं धर्मसाधनं स्वर्गमोक्षप्रदं नृणां दुर्लभं च अन्ययोनिषु व्यास उवाच इति जुक्त्वा सा तदा तेन लीलावत्यातिलज्जिता पुत्रशोकं परित्यज्य ताम् आश्रु विलोचना स्वपराधास्मि पुत्राहं कृता पिता जुदाजिता हत्वा मातामहं ते अत्र हृतं राज्यं पूजेन वै न तं वारयितुं शक्त्या तदाहं न सुतं मम यत् कृतं कर्मं तेनैव न अपराधो अस्ति ते सुतः तौ मृतौ स्वकृतेनैव कारणं त्वं तयोर्नः नाहं शोचामि तं पुत्रं सदा शोचामि तत्कृतं पुत्रस्त्वामसि कल्याणं भगिनी ते मनोरमां न च क्रोधो न च शोको मे त्वयि पुत्र मनागभे कुरु राज्यं महाभाग प्रजापाल सुव्रतः भगवत्या प्रसादेन प्राप्तम् एतत् कंटकं तदा कर्ण्यं वचो नत्वा तां निपनन्दनः जगाम भवनं रम्यं यत्र पूर्वं मनोरमां न्यवश तत्र गत्वा तु सर्वानाहूय मन्त्रिणः दैवज्ञान अथ प्रप्रच्छ मुहूर्तं दिवसं शुभं सिंहासनं तथा हेमं कारयित्वा मनोरमं सिंहासने स्थिता देवी पूजयिष्ये सदाप्यहम् स्थापित्वाम् आसने देवी धर्मार्थ काम मोक्षदां राज्यं पश्चात् करिष्यामि तदा रामादिभिः कृतं पूजनीया सदा देवी नागैकैजनैः मानीया शिवा शक्ति सर्वकामार्थ सिद्धिदा इति जुक्ता मंत्रिणास्ते हेतु चक्रतुः राजशासनं प्रसादं कारयामासो शिल्पिभिः सुमनोहरं प्रतिमां कारयित्वाथ अथ मुहूर्ते अथ शुभे दिने द्विजाना आहूय वेदज्ञान स्थापयामास भूपते हवनं विधिवत कृत्वा पूजयित्वा अथ देवतां प्रसादे मतिमान् देव्या स्थापयामास भूमिपः उत्सवः तत्र संवृत्तो वादित्राणां च निःशुनैः ब्रह्मणानां वेद घोषैः गानैस्तु विविधैः नृपः व्यास उवाच प्रतिष्ठाय शिवां देवी विधिवद देववादिभिः पूजां नानाविधां राजा चकार इति विधानतः कृत्वा पूजा विधिं राजा राज्यं प्राप्तं स्वपैतृकान् विख्यातं च अंबिकां देवी कौशलेषु बभूव राज्यं प्राप्य नृपं सर्वसमन्तक नृपान् अथ बसे चक्रे अति धर्मिष्ठान् धर्म विजयी नृपः यथा राम स्वराजे दिलीपस्य रघुर्यथा प्रजानां वै सुखं तद्वन्मर्यादापि तथा भवत धर्मो वर्णाश्रमाणां च चतुष्पादा भवता तथा नाधर्मे रमते चित्तं केषामपि महीतले ग्रामे ग्रामे च प्रसादाश्च चक्रुः सर्वे जनाधिपः देव्या पूजा तदा नित्या कौशलेषु प्रवर्तितः सुबाहुरपि काश्यां तु दुर्गायाः प्रतिमा शुभा कारयित्वात् प्रसादं स्थापयामास भक्तितः तत्र तस्या जना सर्वे प्रेम भक्ति परायणाः पूजां चक्रु विधानेन यथा विश्वेश्वरस्य विख्यातं सा बभुवाह दुर्गा देवी धरातले देशे देशे महाराजा तस्या भक्ति व्यवर्धत सर्वत्र भारते लोके सर्ववर्णेषु सर्वदा भजनीया भवानी तु सर्वेषाम् अभवत् तदा शक्ति भक्ति रता सर्वे ये मानीनश्चाप भवन नृपः आगमोक्तैरथ स्तोत्रैः जप्य ध्यानपरायणः नवरात्रेषु सर्वेषु चक्रुः सर्वे विधानतः अर्चनं
वनम याज्ञम दिव्या भक्ति पराजना श्रीमद्देवी भागवते पुराणे अष्टादश सहस्रयां संहितायां तृतीय स्कंधे देवी स्थापन वर्णन नाम पंचविंशोऽध्यायः। हो गया।